हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। व्यास विरचित महाभारतान्तर्गत विष्णु सहस्रनाम स्तोत्रम्। एतस्यापि प्रतिपदार्थं पूर्वं वयं कृतवन्तः। तत्र मम विद्यार्थिनः पृष्टवन्तः इति। तत्र कोविड समये एतस्य मुद्रणम् आसीत्। तस्यापि कानिचन सेलेक्टेड् आडियोस् अत्र आरोसूर्य मध्ये अप्लोड् कुर्वन्तः स्मः। एतदपि उपयोगं कुर्वन्तु इति प्रार्थये। एतस्य मूलं शङ्करभाष्यं, किन्तु एत अर्थकथनसमये व्याकरणविषये किमपि विशेष अवधानं किमपि नासीत्। बालाः सरलसंस्कृतेन एतस्य अवगमनं प्राप्नुयुः, ते अवगच्छन्तु इति एव प्रयत्नः आसीत्। अतः तेलुगु वाळ्ळु कूडा यत्किञ्चित् संस्कृतज्ञानम् अस्ति चेदपि ఏమాత్రం సంస్కృత జ్ఞానం ఉన్నవాళ్ళు కూడా ఇది అర్థం చేసుకోగలరు, వాళ్ళు కూడా వినే ప్రయత్నం చేయొచ్చు. అందుకని ఈ విష్ణు కానీ అద్భుతంగా ఉందండి ఇది కూడా. అందుకని విష్ణు సహస్రనామ స్తోత్రం కూడా అందరూ కూడా ఆదరిస్తే చాలా బాగుంటుంది. శంకరాచార్యులు గారి భాష్యం ఆధారంగా చేసుకున్నాం కనుక ఇందులో అక్కడక్కడ ఉపనిషత్తుల విషయం, వేద విషయాల్లో కూడా చర్చలు వచ్చాయి. శృతి స్మృతి రెండు కూడా తలుచుకుంటూ చేశాము. కాకపోతే పిల్లలతోటి చర్చిస్తూ జరిగినట్టుగా ఉంటాయి. అక్కడక్కడ కొంచెం ఏదో కాస్త వినోదంగా మాట్లాడుకున్నవి ఉంటాయి, వాళ్ళు అడిగిన వాటికి సందేహాలు నివృత్తి చేసినవి ఉంటాయి. అందుకని సాధారణంగా ఇది కూడా అందరూ కూడా ఆస్వాదించగలరు, మీ అందరికీ ఉపయోగపడాలి అని కోరుకుంటూ ఇది కూడా పంపిస్తున్నాము. శ్రద్ధగా వినగలరు. నమో నారాయణాయ. రామో విరామో విరజః మార్గో నేయో నయోనయః వీరః శక్తిమతాం శ్రేష్ఠః ధర్మో ధర్మ విదుత్తమః. रामः अब वक्तव्यं चेत् रामशब्दस्य बहवः अर्थाः सन्ति, किन्तु अत्र एकं तु अर्थं स्वीकुर्मः इत्युक्ते योगिनः एतस्मिन् आनन्देन निवसन्ति. एतस्मिन् इत्युक्ते योगिनः स्वहृदयेषु एतेन सह इत्युक्ते भगवता विष्णुना सह आनन्देन क्रीडन्ति इति रामशब्दस्य अर्थः वस्तुतः क्रीडा इति अर्थः. का क्रीडा इत्युक्ते योगिनः हृदये भगवता सह क्रीडन्ति इति रामशब्दस्य अर्थः. योगिनः रामे क्रीडन्ति. रामः कुत्र अस्ति? योगिनां मनसि एव अस्ति, योगिनां हृदये एव अस्ति. इत्युक्ते संग्रहेण रमते इति रामः इत्युक्ते आनन्दं ददाति इति रामः. रामशब्दस्य अर्थः आनन्दं ददाति इत्युक्ते अत्र रममाणः इत्युक्ते अत्यन्त आनन्द. क्रीडा कदा भवति? यदा सर्वे आनन्देन भवन्ति चेदेव किल क्रीडा भवति. अतः रामशब्दस्य क्रीडा इति अर्थः. ओके, अतः रमते अपि च रमयति इति रामः. स्वयम् आनन्दस्वरूपः. ये रामम् इत्युक्ते भगवन्तं मनसि स्थापयन्ति तेषामपि आनन्दं जनयति. आनन्दकारकः इति अर्थः. विरामः. विरामः इत्युक्ते विराम शब्दं सर्वे जानन्ति, विश्रान्तिः इति अर्थः सामान्यतया. अत्र किम् इत्युक्ते सर्वे प्राणिनः एतस्मिन् विश्रान्तिं स्वीकुर्वन्ति. सर्वे जीवाः एतस्मिन् इत्युक्ते कस्मिन्? विष्णु भगवति. ओके, विष्णोः मध्ये सर्वे प्राणिनः विरामं. विश्रान्तिः इत्युक्ते कः अर्थः? विरामः इत्युक्ते कः अर्थः?
किमपि कार्यं कृत्वा वयम् आनन्देन विश्रान्तिं स्वीकर्तुम् इच्छामः खलु, तदपि कश्चन आनन्दः। श्रमः भवति तदा विश्रान्तिं स्वीकुर्मः, विरामं स्वीकुर्मः। इत्युक्ते विरामः इत्युक्ते तात्कालिक तत्र विश्रान्तिः, कार्यतः विरमणम् इति अर्थः, विरामः। अनन्तरं पुनः आगच्छामि तत् सर्वमपि। विरजः, विरजः इति शब्दस्य इत्युक्ते एते गुणः रजस्तमो गुणाः एतस्मिन् न सन्ति। सत्त्वरजस्तमो गुणाः इति गुणत्रयम्, तत्र रजः तमः इति गुणाः एतस्मिन् न सन्ति, केवलं रजोगुणः एव एतस्मिन् अत्र भवति। इत्युक्ते क्षम्यतां, सत्त्वगुणः एव भवति, रजः तमः गुणाः एतस्मिन् नास्ति। विरजः इत्युक्ते रजः तमः इति गुणाः न सन्ति इति। मार्गः, मार्गः इत्युक्ते किमपि वे इति वा पात् इति वा। कः मार्गः? किमपि मोक्षं नयति अथवा उत्तममार्गं नेतुं सः मार्गः अपि भगवान् एव। नेयः, नेयः इत्युक्ते किं? वयं तत् मार्गं प्रति अस्मान् नयति, नयनमपि सः एव करोति। अनन्तरं नयः इति अपि शब्दः अस्ति, पश्यतु अत्र मार्गः, नेयः, नयः। नेयः इत्युक्ते फिसिकलि किमपि अस्मान् स्वीकृत्य नयति इति न, ज्ञानेन नयति इति नेयः। ओके, नयः इत्युक्ते अस्मान् हस्तेन स्वीकृत्य नयति इति, फिसिकली अस्मान् नयति इति नयः। मार्गः इत्युक्ते सः मार्गः यस्मिन् मार्गे गच्छति, पुराणम् इति वा वेदम् इति वा तत्र किमपि पठित्वा तस्य तपः रूपेण तत् ध्यानं कृत्वा यदि गच्छामः, तत् ध्यानमपि एषः एव। यः ध्यानं करोति सः अपि एषः एव। ध्याने यं स्मरति सः अपि एषः एव इति त्रयमपि। स्पष्टं वा? ध्यानमपि एषः, ध्यानं यः करोति सः अपि एषः एव। ध्यानं कस्य कृते करोति, तत् सब्जेक्ट् अपि एषः एव, विषयमपि एषः एव इति। मार्गः, नेयः, नयः। नेयः इत्युक्ते ज्ञानस्वरूपः, नयः इत्युक्ते नयति इति, मार्गः इत्युक्ते विषयः, यस्मिन् मार्गे वयं नयामः तत्। अनयः इत्युक्ते, अनयः इत्युक्ते अत्र न नयति इति न, इत्युक्ते एतं कोऽपि न नयति, इत्युक्ते एतस्य उपरि कोऽपि नायकः नास्ति। अवगच्छति? एतस्य उपरि कोऽपि नायकः नास्ति इति अनयः, इत्युक्ते स्वतन्त्रः इति। अनन्तरं वीरः, पराक्रमशाली, शक्तिमतां श्रेष्ठः, इत्युक्ते ये शक्तिमन्तः सन्ति तेषु सर्वेषु अपि एषः श्रेष्ठः। धर्मः इत्युक्ते धर्मस्वरूपः। अनन्तरं धर्मविद् उत्तमः, यदा पूर्वं शक्तिमतां श्रेष्ठः इति उक्तवान्, इत्युक्ते ये शक्तिमन्तः जनाः सन्ति तेषु एषः श्रेष्ठः। अत्र धर्मविदुत्तमः इत्युक्ते ये धर्मं जानन्ति तेषु सर्वेषु अपि एषः श्रेष्ठः इति। अत्र शङ्करभाष्यम् इति अत्र पुस्तके किमस्ति तदपि दृष्ट्वा किञ्चित् वदामि, भवतां किञ्चित् अस्पष्टमस्ति इति भावः। रामः इति शब्दस्य कः अर्थः इत्युक्ते योगिनां हृदये क्रीडति। एषः भगवान् योगिनां हृदये क्रीडति। आङ्ग्लभाषायां रामशब्दस्य प्लेजेंट इति, प्लीजिंग इति अर्थाः सन्ति रामशब्दस्य। ఓకే, యోగుల హృదయములలో క్రీడించువాడు.
ఓకే, యహ యోగినాం హృదయే క్రీడతి సహ రామః. స్పష్టం వా? అవగచ్చతి? యోగినాం హృదయే యహ క్రీడతి సహ రామః. ఓకే, యోగినాం హృదయేషు క్రీడతి విరామः. విరామः విరాमः इत्युक्ते किं? सामान्यतया इत्युक्ते तत्र कश्चन विश्रान्तिः इति वयं वदामः. तात्कालिकं कार्यतः स्थगनम् इति. अत्रापि मुगिम्पु इति वा कश्चन तेलुगुशब्दः अस्ति. इत्युक्ते अत्र किं वदन्ति? विरामः इत्युक्ते प्रलयकाले सर्वं लोकं सर्वमपि तस्य हृदये स्थापयति. तात्कालिकरूपेण विश्रान्तिरूपेण स्थापयति इति विरामः. पश्यतु, रामः विरामः. रामः इत्युक्ते योगीश्वराणाम् अन्तः क्रीडति इति रामः. विरामः उल्टा. उल्टा इत्युक्ते किम्? प्रलयकाले एतस्य अन्तः सर्वे निवसन्ति. स्पष्टं वा? रामः योगिनां हृदये निवसति. ओके, विरामः रामस्य हृदये लोकं सर्वं निवसति. आपोजिट्. ओके, इत्युक्ते योगिनां हृदयेषु अपि अहमेव अस्मि, मम हृदये सर्वे सन्ति, सर्वम् अहमेव इति अत्र अर्थः. रामः विरामः इति. ओके, अनन्तरं विरतः. विरतः इति अहम् उक्तवती वा? विरजः इति उक्तवती वा? विरजः वा विरतः वा? विरजः विरजः एव अस्ति वा? మమ పుస్తకే వీరా తో బ్రాకెట్ లో ఉంది, జో బయట ఉంది. వీరా జో ఉంది, తో బయట లోపల బ్రాకెట్ లో ఉంది. ద్వయమపి अस्ति वा? अदे विरतः विरजः. हा, तदेव अत्रैव किञ्चित् भ्रमः आसीत्. विरतः इत्युक्ते रतिः. रतः इत्युक्ते तत्र प्रेम इति वा आनन्दः इति वा अर्थः. तद् नास्ति इति विरतः. ओके, विरजः इत्युक्ते रजस्तमो गुणाः न सन्ति. रजः इत्युक्ते रजोगुणम् इति स्वीकुर्मः. ओके, गुणानां विषये वयम् अद्य भगवद्गीतायाम् अग्रे पठामः. उत्तमम् अस्ति. ओके, तत्र रजोगुणरहितः विरजः. ओके, विरतः इत्युक्ते तत्र अनावश्यक आकर्षणं नास्ति इति विरतः इत्युक्ते. इतोपि वक्तव्यं चेत् प्रापञ्चिकविषयेषु अनासक्तः. अत्र एकमेव स्मरन्तु, आसक्तिः नास्ति इत्युक्ते तत्र किमपि तत् त्यजतु इति अर्थः न. तद् विना न जीवामि इति मास्तु. प्रापञ्चिकविषयेषु वर्ल्ड्ली तत्र कम्फर्ट्स् वा वर्ल्ड्ली सर्वमपि आवश्यकं, किन्तु सर्वमपि केवलम् अनुभूतिः. तत्र किमस्ति इति ज्ञातव्यं, तावत्पर्यन्तमेव. तद् नास्ति चेत् जीवितुं न शक्यते इति भावना न भवेत्. तावत् अटाच्मेण्ट् वा सङ्गः न श्रेयः इति सामान्यतया अर्थः. अत्र भगवतः स्वरूपं तदपि तदेव वदामि. यदि प्रापञ्चकविषयेषु वयं दूरे गच्छामः इत्युक्ते अत्र किमपि अस्माकं किमपि नास्ति, तदपि भगवान् एव करोति. सङ्कल्पमपि भगवान् ददाति. यदि भवान् किञ्चित् सहकारं तर्हि सः करोति, तर्हि भगवान् एव प्रापञ्चिकविषयेषु भवन्तं किञ्चित् दूरं स्थापयति. ओके, इत्युक्ते दूरं स्थापयति इत्युक्ते किं करोति? तस्मिन् पतित्वा भवान् अन्यत् सर्वं न विस्मरतु इति स्थितिः न भवतु इति भगवान् प्रयत्नं करोति. ओके, अनन्तरम् अत्र विरतः इति शब्दस्य अत्र गिवन् अप् इति आङ्ग्लभाषायाम् अस्ति. अत्र त्यागः वा निष्क्रमणं वा इति वयम् अर्थान् स्वीकर्तुं शक्नुमः. नेयः इति शब्दस्य ज्ञानमार्गे जीवं स्वस्मिन् स्थापयति इत्युक्ते ज्ञानं वयं चिन्तितवन्तः किल. अतः एतत् पदत्रयमपि एकवारं नयामः. मार्गः, नेयः, नयः. ओके, अत्र मार्गः इत्युक्ते यस्मिन् मार्गे मुमुक्षोः गच्छन्ति
ओके सः मार्गः मार्गः इत्युक्ते किम् यस्मिन् मार्गे इत्युक्ते किम् आध्यात्मिकमार्गः ओके सः मार्गः अपि एषः एव मार्गे किं वदति किमपि विषयं वदति किल एतदेवं करोति इति वदति अनेन भवतः एवं प्राप्नोति इति विषयं वदति तत् ज्ञानमपि एषः एव नेयः इत्युक्ते ओके नयः इत्युक्ते यः गच्छति ओके यः तस्मिन् आध्यात्मिकमार्गे गन्तुम् इच्छति तं यः नयति सः अपि एषः एव अतः अत्र त्रयमपि एषः एव पश्यतु उदाहरणार्थं किमपि तत्र यत्किमपि भवन्तः किमपि कम्पनी मध्ये किमपि कार्यं कुर्वन्ति अथवा अन्यत् किमपि साधयितुम् इच्छन्ति सर्वमपि इदानीं भवान् यत् कार्यं करोति तत्र कार्यालये तत्रापि भवान् एव ओके गृहे तत्र कार्यं कृत्वा आगत्य यत् गृहस्य संरक्षणं करोति तदपि भवान् एव ओके कार्यद्वयं प्रचलति वा न वा व्यक्तिः एकः एव तत्र कम्पनी मध्ये कार्यमपि प्रचलति गृहमपि चलति द्वयस्यापि कारकः भवान् एव तदा भगवान् अपि कार्यमपि मुमुक्षु मार्गम् अपि सः एव दर्शयति यः गन्तुमिच्छति तं नयति अपि सः एव तस्मिन् यत् ज्ञानमस्ति तत् ज्ञानमपि स एव ओके स्पष्टं वा किमपि अस्पष्टमस्ति वा अत्र नेयः इत्युक्ते किमपि अत्र आङ्ग्लभाषायां किमपि दीपः टु बि लेड् टु इति आङ्ग्लभाषायाम् अस्ति मार्गः इत्युक्ते पात् इति अस्ति नयः इत्युक्ते यः नयति लीड् करोति सः इति अनयः इत्युक्ते तस्य नायकः नास्ति इति अनयः स्पष्टं वा तम् अन्यः कोऽपि एतं न नयति एषः एव जनान् नयति इति अत्र विषयः मान्ये एक डौट् मम कृते एतत् विष्णुसहस्रनामानि इति अस्ति किल रामः विरामः विरजः एतत् सर्वं नामानि किल सर्वाणि नामानि नेयः नयः अपि नाम एव तदेव वदामि किन्तु वयं किं कुर्मः तस्य पदस्य कः अर्थः इति वयं ज्ञातुं प्रयत्नं कुर्मः सर्वमपि तस्य नामानि एव ओके रामः इति अतः रामः इत्युक्ते भवन्तः रामावतारे रामः इति न चिन्तयतु योगिनां हृदये यः तिष्ठति सः रामः इति अर्थः अत्र रामशब्दस्य अर्थः ओके योगिनां हृदये यः भगवान् अस्ति सः रामः योगिनां हृदयेषु रमयति इति रामः अत्र सीतारामः इति अर्थः सर्वदा नास्ति रामशब्दस्य ओके विरामः इत्युक्ते विश्रान्तिः इति वयं जानीमः कीदृशी विश्रान्तिः प्रलयकाले सर्वान् तस्मिन् स्थापयति इति सर्वम् अत्र प्रतिशब्दमपि तस्य नाम एव किन्तु किमर्थं तत् नाम आगतम् इति वयं ज्ञातुं प्रयत्नं कुर्वन्तः स्मः तस्य पदस्य यदि अर्थं जानीमः तर्हि ओहो अतः एतस्य कृते एतं नाम भवन्तः केवलं मार्गः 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 इति नाम शतं वारं वदन्ति चेदपि किन्तु मनसि एतद् अर्थं भवतु मार्गः इत्युक्ते किं मुमुक्षूणां कृते गमनमार्गः इति मनसि कृत्वा केवलं मार्गशब्दं भवान् वदति चेदपि तदपि भगवतः नाम एव किन्तु मनसि तस्य अर्थं स्पष्टं भवेत् मार्गः इति कृत्वा ऐमाक्स् मार्गं यदि स्मरामः तर्हि न भवति मार्गः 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 इति वयं जपं कुर्वन्तः ऐमाक्स् इति नेक्लेस् रोड् इति यदि स्मरणं कुर्मः अत्र हैदराबाद् मध्ये यदस्ति तेन उपयोगः नास्ति तत्रैव गच्छ ऐमाक्स् एव गमनं भवति ओके अतः मार्गः इति यदि स्मरणं भवति तस्य अर्थः मनसि भवेत् वयम् अतः एव बाగా గుర్తుపెట్టుకోండి విష్ణు సహస్రనామం అర్థం వయం కిమర్థం జ్ఞాతుం ఇచ్చామః ఇత్యుక్తే
अर्थम यदि जानीमः तर्हि अस्माकम् अवधानं तिष्ठति इति। ओके, सम्यक् अस्माकम् एकाग्रता तस्मिन् भवति इति कारणात् अर्थं ज्ञातुम् इच्छामः। अवगतं वा? मार्गः, नेयः, नयः इति त्रिस्वरूपमपि भगवान् अस्ति। మూడు ఒకటే పని చేస్తే ధ్యానము ఆయనే, ధ్యానం చేసేవాడు ఆయనే, చేయించేవాడు ఆయనే. ఓకే, స్పష్టం మాత్ర నేయః, ఓకే, మార్గः నయः इत्युक्ते नयः मार्गः इति स्पष्टमस्ति भवतां। प्रायः नेयः इत्युक्ते किञ्चित् अस्पष्टं भवति भवतां। नेयः इत्युक्ते ज्ञानस्वरूपः। किं ज्ञानस्वरूपः? मुमुक्षु मार्गे गन्तुं यत् वदति तत् ज्ञानमपि भगवान् एव इति स्पष्टं वा? अनयः नायकरहितः, वीरः हीरोइक् पराक्रमः, असमर्थः इति। शक्तिमतां श्रेष्ठः इत्युक्ते ब्रह्मादयः ये सन्ति तेषामपेक्षया अपि श्रेष्ठः। वयं गतवारं तत्र भगवद्गीतायामपि पठितवन्तः। सृष्टिं यः करोति तत् ब्रह्मापि भगवतः एव रूपं। सः एव प्रकृतेः निर्माणं कृतवान्, तत् प्रकृति एव ब्रह्म इति वयं भगवद्गीतायां पठितवन्तः। सः पुरुषः अस्ति, ब्रह्मा प्रकृतिः अस्ति। ओके, బ్రహ్మ వయం కేవలం సృష్టికర్త బ్రహ్మ అయితే పూర్వం పఠితవంతः. మనం కొంచెం ఇప్పుడు ఇవాళప్పుడే 400 నామాని, చతుశ్శతం నామాని సమాప్యతే. ఓకే, 400 పేర్లు వచ్చేప్పటికి ఇంకా సృష్టికర్త బ్రహ్మ అన్నదానికి మనకి డీప్ గా అర్థం తెలియాలి. సృష్టి బ్రహ్మ ఇత్యుక్తే ప్రకృతి, తదపి భగవతః కశ్చన భాగः, భిన్నः అన్యः కోపి నాస్తి। भगवान् यः अस्ति सः पुरुषः अस्ति, तेन निर्मित प्रकृतिः एव ब्रह्म। भगवद्गीतायां वयं पठितवन्तः। अस्तु इति अत्र शक्तिमतां श्रेष्ठः, ब्रह्मादीनाम् अपेक्षया सः शक्तिमान्। धर्मः इत्युक्ते अत्र धर्मं, तत्र धर्ममार्गेण ये आराधनं कुर्वन्ति, ओके, तादृश भगवान् योग्यः पुरुषः। एतमेव आराधनं कुर्वन्ति, विष्णुमेव आराधयन्ति इति। इत्युक्ते धारणां कारयति इति धर्मः। धर्मशब्दाనికి అర్థం ఏంటండి? ధారయతి ఇది ధర్మः తెలుసా? అంటే అంటే ధారయతి అంటే ఏంటి? ఒక మనల్ని ధరించేది, ఇక్కడ మనం వేసుకునేది, అంటే మనం తొడుక్కునేది అనుకున్నాం. కరెక్ట్ గా ధారయతి, వస్త్రం ధరతి, వస్త్రం ధారయతి అంటాం. ఓకే, అంటే ధారయతి ఇది ధర్మ అంటే ఏమిటండి? మనం తొడుక్కునేది అంటే ఏంటండి? అంటే పద్ధతి. ఎస్, మేనర్ ఇది ఆంగ్ల భాషాయాం కశ్చన శబ్దः अस्ति। ओके, वस्तुतः धर्मः इति शब्दस्य तत् अहं किञ्चित् पूर्वमेव दृष्टवती। अस्माकं प्रधानमन्त्रिणं धर्मशब्दस्य कः अर्थः इत्युक्ते आङ्ग्लभाषायाम् समानशब्दः एव नास्ति इत्युक्तवन्तः। यतः रैटर्स्नेस् इति वगैरह वगैरह वयं वदामः। ओके, यदि भवन्तः यदि आङ्ग्लपण्डितः तर्हि भवन्तः अन्विषन्तु। यतः పదే వదామి, కృపయా మీరు అందరూ బాగా తెలుసుకోండి. సంస్కృత శబ్దస్య వ్యుత్పత్తి ఇత్యుక్తే సమ్ డెఫినిషన్ ఇస్ దేర్. ఓకే, ధర్మः ఇత్యుక్తే ధారయతి ఇది ధర్మः, तद् आङ्ग्लपदस्य तादृशी स्थितिः नास्ति। तद्वदामि, एकम् एक्स्प्लेन् कर्तुं शक्तिः, अतः वी केन् क्रियेट् संस्कृतशब्दानां निर्माणं कर्तुं वयं शक्नुमः इति वदन्ति। ओके, तथा अपि अस्तु एवं धर्मः इत्युक्ते अत्र ड्यूटी इति, ला इति भिन्न भिन्न। धर्मविदुत्तमः इति शब्दस्य अर्थः
श्रुतिः स्मृतिः सर्वमपि एतस्य आज्ञया एव भवति। एषः धर्मवित् उत्तमः। धर्मवित् इत्युक्ते किम्? यः धर्मं जानाति सः धर्मवित्। ओके, अत्र शब्दः कः? धर्मविद् उत्तमः। तेषु सर्वेषु अपि एषः उत्तमः। ये धर्मं जानन्ति तेषु सर्वेषु अपि एषः उत्तमः। किमर्थं? कथम् एषः उत्तमः अभवत् इति वदन्ति चेत् श्रुतिः स्मृतिः, स्मृतिः इत्युक्ते पुराणादि शास्त्राणि, श्रुतिः इत्युक्ते वेदं, तत् सर्वमपि कथमस्ति? एतस्य आज्ञया एव तत् सर्वमस्ति किल। वेदे वेदे सर्वमपि एषः एव सर्वस्यापि निर्माणकर्ता एषः एव किल। एषः यदा वदति तदा एव श्रुतिः अपि वदति। अतः सर्वेषु अपि एषः श्रेष्ठः इति अर्थः। स्पष्टं वा? सन्देहः अस्ति वा इतोपि किमपि? अद्य अग्रे गच्छामि वा? रामः विरामः विरजः मार्गः नेयः नयः अनयः शक्तिमतां श्रेष्ठः धर्मः धर्मविदुत्तमः। स्पष्टं वा? अग्रे गच्छामि वा? गच्छतु मान्य। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः इति। इत्युक्ते वैकुण्ठः इत्युक्ते वैकुण्ठं, वैकुण्ठशब्दस्य कः अर्थः? वस्तुतः वयं एतावत् पर्यन्तम् आगतवन्तः। भवतां ज्ञानार्थं वदामि, अत्र तु अनयः इति वयं पूर्वश्लोके पठितवन्तः किल, तदेव 400 श्लोकाः शब्दम् इति, क्षम्यतां, 400 शब्दः इति अस्ति तत्र। अत्र पुस्तके लिखितमस्ति, यदि भवन्तः स्थापयन्ति चेत् स्थापयन्तु। 400th वर्ड् तदस्ति अनयः इति। ओके, 400 एतावता समाप्तम्। तर्हि अग्रे वदामि वा अत्र मा स्थगयामि वा? एकः एव भगवद्गीता वदामि वा? स्थगयामि वा एतत्? 400 तु उक्तवन्तः, किन्तु श्लोकः तु एकः एव उक्तः, चिन्ता नास्ति वा? अस्तु, यद्यपि स्पष्टं तु अस्ति किल, अवगतं किल। अस्तु, चिन्ता पश्यामः अग्रे। वैकुण्ठः पुरुषः प्राणः। అసలు భగవద్గీత ఇదొకటి చెప్పేసుకుని భగవద్గీతకి వెళ్దామా లేదా ఇప్పుడే వెళ్ళిపోతారా? యథా వదంతి తథా భవతాం పునః అస్తు ఆరంభం కరోమి. 400 वयं यदा रौण्ड् फिगर् भवति तदा स्थगयामः किल, अतः अग्रे अनुवर्तयामः.